గారి నాయకత్వం, నారా చంద్రబాబు నాయుడు గారి నాయకత్వం, లోకేష్ బాబు గారి నాయకత్వం. జై తెలుగుదేశం. పరమాత్మ దేవతా ప్రాణాయామి యోగ. ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం. ఓం తత్సవితుర్వరేణ్యం భర్గో దేవस्य धीमहि धियो यो नः प्रचोदयात्. ओमा पूज्योतिर्सामृतं ब्रह्मभूर्भुवस्सुवरों शुभायां शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीयप्रार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे अस्मिन् वर्तमाने व्यवहारिके चान्द्रमानेन अस्याः प्रभवादि सृष्टि संवत्सराणां मध्ये श्रीमङ्गलकरक्रोधि नाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे शुक्लपक्षे एकादश्यायां तिथौ वासरः वासरस्तु भृगुवासरयुक्तायां शुभनक्षत्रशुभयोगि शुभकरणे मङ्गलविशेषणविशिष्टायां अस्यां शुभतिथौ अस्य श्रीदेवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमतिकलाण्डकोटि ब्रह्माण्डनायकस्य श्री अभयाञ्जनेय स्वामी देवता प्रीत्यर्थं प्रातःकाल पञ्चामृताभिषेकानन्तर अष्टोत्तरशत दिव्यनाम पूजां समर्पयामि। अस्य श्रीदेवदेवस्य अस्य यजमानस्य गोत्रोद्भवस्य आर्काल गोत्रोद्भवस्य अमरनाथ रेड्डिगारनामधेयस्य सधर्मकान्तायाः रेणुकम्मनाम्न्याः प्रसेन रेड्डिगारनामधेयस्य प्रीतिकम्मनाम्न्याः इरीन रेड्डिगारनामधेयस्य तायरम्मगारनामधेयस्य श्रीनाथ रेड्डिगारनामधेयस्य अनीशम्मनाम्न्याः उज्ज्वल कृष्णारेड्डी रामप्रज्वल रेड्डिगारनामधेयस्य तस्य सह कुटुंबानां सपुत्रकस्य सबान्धवस्य क्षेमस्थैर्य धैर्य वीर्य अभयायुरारोग्य ऐश्वर्याभिवृद्धिरस्तु सर्वकार्य अनुकूलता फलसिद्धिरस्तु। ये ग्रह अरिष्टानेषु अत्यन्तु शुभफलाप्त्यर्थं श्री अभयाञ्जनेय स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। राजद्वारे सर्वकार्य अनुकूलता फलसिद्धिरस्तु। राजकीय उन्नति अनुग्रह प्रसाद फलसिद्धिरस्तु। इष्टकाम्यार्थ फलसिद्धिरस्तु। मनस्संकल्प परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। श्रीश्वर देवदेवतन्नः पनिसेनाधिपदेवदेवतन्नः भगवान् वेङ्कटदेवदेवतन्नः श्री श्रीनिवास कुलदेवतन्नः श्री श्रीनिवास परदेवतन्नः श्री श्रीनिवास परमन्द्रतन्नः श्री श्रीनिवास परमान्द्रतन्नः वज्राद्यैर्भाग्यलक्ष्मीः करतलकमले सर्वधाधानलक्ष्मीः दोर्दण्डैर्वीरलक्ष्मीः हृदय सरसिते भूतकारुण्यलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः करतलकलां सर्वधाधानलक्ष्मीः। ॐ श्रीर्वच्चस्वमायुष्यमारोग्यमाविधाशोभामानं वदीयते धान्यं धनं वसुं बहुपुत्रलाभं सदसंवत्सरं दीर्घमायुः शतमानं भवति शताय पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये च प्रतिष्ठति इति प्रतिष्ठति। सुमङ्गलीर्यं वधूरिमागं समेधवत्सदा सौभाग्यमस्यै विश्वायादास्तं विपरेतनाः दीर्घसौभाग्यलक्ष्मी कटाक्षफला प्राप्तिरस्तु। नित्यसुमङ्गली अनुग्रहप्रसाद फलप्राप्तिरस्तु। समायुष्यमारोग्यमाविधाशोभामानं वदीयते धान्यं धनं वसुं बहुपुत्रलाभं सदसंवत्सरं दीर्घमायुः शतमानं भवति शताय पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये च प्रतिष्ठति सर्वकार्यानुकूलता फलसिद्धिरस्तु। मनोभीष्टता मनस्संकल्प अनुग्रह प्रसाद सिद्धिरस्तु। राजद्वारे सर्वकार्यानुकूलता फलसिद्धिरस्तु। राजकीय उन्नति अनुग्रह प्रसाद फला प्राप्तिरस्तु। पदे पदे पुनर्दर्शन प्राप्तिरस्तु। ये ग्रहारिष्टानेषु अत्यंत शुभफलाप्त्यर्थं श्री अभयाञ्जनेय स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। राजद्वारे दिग्विजय कटाक्षफला प्राप्तिरस्तु। दीर्घ सुमंगली कटाक्षफल सिद्धिरस्तु। नित्य सौभाग्य लक्ष्मी अनुग्रह प्रसाद फला प्राप्तिरस्तु। राइट ना राइट తీసుకొని నువ్వు లెక్క ఇట్లా ఇంటికి పోయినప్పుడు అట్లా దేవుని దగ్గర పెట్టేసి తెచ్చి అదే చిన్న పిల్లవాళ్ళు కానీ కూర్చోాల 10 రూపాయలు కానీ లేదా చిన్న పిల్లలు కదా
ఆ ఫోటోలు ఉన్నాయి బాగా ఉండాలన్నా ఉన్నాయన్నా ఉన్నాయన్నా ఈరోజు ఇద్దో అన్ని తీసి పెట్టుకో. సరే 22 డబ్బులు ఎట్లా క్యాష్ కదా కట్టేది అదే దానికి వేరే పని ఉంది లేని చెప్పి వాళ్ళు ఇచ్చిన దానికి వాల్యూ లేకుండా పెడుతుంది కదా. పిల్లలు రిటర్న్ ఇచ్చింది స్కూల్ పిల్లలు వాళ్ళ ఇంట్లో నుంచి తెచ్చి పరిస్థితి తెచ్చింది. ఇందులో వాడు మాకు లెక్కలు వాస్తు దీంట్లో మాత్రం ఈచ్ పేజ్ పెట్టాలి. చివరిలో కూడా పెట్టచ్చు, పెంచిలో పెట్టు.